येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि गुरुत्रयं नमस्ते तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं। इदानीम् अपि पदार्थसंभावना इत्यादि सूत्रं प्रचलति। तत्र सूत्रस्य विवरणं तु जातं। येषु द्योतेषु अपिः उक्तसंज्ञः स्यात् इति उक्तं। तत्र पुनः एकैकस्य शब्दस्य विवरणमपि अस्माभिः दृष्टं। येषु द्योतेषु अपिः उक्तसंज्ञः स्यात्। तत्र पदार्थः इति पदस्य अर्थः इति तत्रापि न श्रूयते महोदय। हरि ओम्। श्रूयते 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 आचार्य। आम्। भवत्याः मोबैल् वा यत् डिवैस् अस्ति तत्र वाल्यूम् किञ्चित् वर्तते। तत्र पदस्य अर्थः पदार्थः तत्र शब्दस्य प्रयोगेण विना अर्थस्य बोधकत्वम् अपि न सम्भवति इति पदार्थविषयः। तदनन्तरं संभावना नाम शक्त्युत्कर्षं दर्शयति इति उक्तं। तदनन्तरम् अन्वसर्गः नाम कामचारानुज्ञा। तदनन्तरं पुनः गर्ह इत्युक्ते निन्दा। तदनन्तरं पुनः समुच्चयः समूहः अनेकपदार्थानाम् एकत्रीकरणम् इति एवं तस्य अर्थः अपि विवृतः मया। तदनन्तरं एकक्षणम् तर्हि तत्र सर्पिषोऽपि स्यात् इति विषयः अस्माभिः चर्चितः। अनुपसर्गत्वात् नशः इति सामान्यविवरणं तत्र दत्तं। तत्र विशेषविवरणं तत्र चलति स्म। ह्यस्तन अस्माकं गतवर्गस्य विषयः सः आसीत्। तत्र वयं काश्चन विषयान् कञ्चन प्रथमवाक्यविषये संभावनायां लिङ् तस्या एव विषयभूते भवने कर्तृदौर्लभ्यप्रयुक्तं दौर्लभ्यं द्योतयन् अपि शब्दः स्यात् इत्यनेन सह सम्बध्यते इति वाक्यम् अस्माभिः चर्चितं। तस्य विवरणं भवन्तः स्मरेयुः। आम्, एकक्षणम्। एतत् वयम् एतदेकवारं तत्र द्रष्टुम् अहं पुनः दर्शयामि। पश्यतु, तत्र विषयः चर्चितः अस्माभिः। सर्पिषः अपि स्यात् इति वाक्यं। तत्र क्रिया अस्ति स्यात्। कर्ता कः इति प्रश्नः। तर्हि क्रियासम्बन्धः अपि इत्यनेन सह अस्ति, तस्मात् अपि कर्ता। प्रश्नः जातः अपि इति वस्तुतः असत्त्वभूतमस्ति। अर्थात् तस्य किं भवति, कर्ता इति असत्त्ववाची अस्ति इति कृत्वा तद् अपि इति तस्य अपि इति अव्ययं। तर्हि कथं कर्ता कथं भवति इति चर्चितः। तर्हि तत्र उक्तम् अपि इति अपि इत्यस्य केवलम् अपि इति सामान्य किञ्चित् अव्ययत्वम् अव्ययार्थः नास्ति। अत्र अपि इत्यस्य अप्रयुक्तशब्दस्य अर्थः तत्र भवति। इत्युक्ते अप्रयुक्तः शब्दः दौर्लभ्यं, दुर्लभता। तस्य दुर्लभतायाः तत्र अर्थः तत्र अस्ति सर्पिषः अभावः इति तस्य आशयः। दुर्लभता शब्दः अप्रयुक्तः, तस्य अर्थः दौर्लभ्यम्। अपि इत्यनेन द्योत्यते। अपि शब्देन अप्रयुक्तस्य
शब्दस्य अर्थस्य द्योतनं भवति, तस्मात् सः कर्ता। कस्य अप्रयुक्तस्य शब्दस्य इति अभावं केन शब्देन तद् दर्शयति दौर्लभ्यं वा यत् तत्र अस्ति। तत्र सर्पिषः बिन्दोः, तत्र बिन्दुशब्दः अनुच्चारितः, बिन्दुशब्दः अनुक्तः, परन्तु तस्य अनुक्तस्य अनुच्चारितस्य बिन्दुशब्दस्य अर्थः केन केन बोध्यते? अपि इत्यनेन द्योत्यते अत्र इति वयं तत्र प्रथमवाक्यस्य चर्चां वयं कृतवन्तः। एतावत्पर्यन्तम् अहं तस्मादेव बिन्दुशब्दस्य अर्थस्य द्योतकता अपि इत्यनेन इति समन्वयः जातः। बिन्दुशब्दः अनुक्तः, बिन्दुशब्दस्य अर्थस्य द्योतकता भवति अपि इत्यनेन। इत्युक्ते सर्पिषः अपि स्यात् इत्युक्ते सर्पिषः बिन्दुरपि न स्यात् इति तस्य अर्थः भवति। निन्दा अस्ति, तत्र किञ्चित् उपहासः अस्ति, उपहासात्मकं वाक्यमेतत्। अर्थात् तत्र न्यूनतां दर्शयति, अत्यन्तदौर्लभ्यतां दर्शयति इति तस्य आशयः। तदेव मनसि निधाय आचार्यः तत्र तस्याः एव इत्युक्ते सम्भावनायाः एव, तस्याः एव सम्भावनायां लिङ्, सम्भावनायां लिङ्, तस्याः एव इत्युक्ते सम्भावनायाः एव विषयभूते भवने तत्र कर्तृदौर्लभ्यप्रयुक्तं दौर्लभ्यं, कर्तृदौर्लभ्यप्रयुक्तं यदा तत्र दुर्लभतायाः तत्र प्रयोगः यदा सर्पिषः बिन्दुपरिवेषणेन तस्य दौर्लभ्यं द्योतयन् अपि शब्दः स्यादित्यनेन सम्बध्यते इति तस्य अर्थः। एवं तस्य वाक्यस्य समन्वयः करणीयः। तर्हि तदनन्तरं पुनः तत्र वयम् अग्रे गच्छामः। इतोपि तत्र वाक्यद्वयम् अस्ति। किं किमस्ति? सर्पिषः इति षष्टि, प्रश्नद्वयमस्ति। वस्तुतः प्रश्नद्वयम् इतोपि पुरतः अस्ति अस्माकं। सर्पिषः इति षष्टि तु तत्र अपिशब्दबलेन गम्यमानस्य बिन्दोः अवयवावयविभावसम्बन्धे इति एकं वाक्यम्। इयमेव हि अपिशब्दस्य पदार्थद्योतकता इति द्वितीयं वाक्यं। द्वितीया तु नैह प्रवर्तते तत्र सर्पिषः बिन्दुना योगः न तु अपिना इत्युक्तत्वात् इति चत्वारि वाक्यानि अत्र सन्ति। तत्र एकैकं वाक्यं वस्तुतः एकैकः प्रश्नः। तर्हि तदाधारेण एकैकस्य प्रश्नस्य उत्तरमस्ति यत्, तस्मात् प्रश्नः पूर्वम् अवगन्तव्यं, तदा प्रश्नः अवगन्तव्यः, तदनन्तरं तस्य उत्तरं वयं चिन्तयामः। तर्हि द्वितीयः, प्रथमप्रश्नः तु मया यः एव प्रतिपादितः तत्र क्लियर् आसीत्। कथं तत्र स्यादित्यनेन अपि इत्यस्य कर्तृत्वं भवति इति विषये अस्माभिः चर्चा कृता। कारणम् अपिशब्दस्य साक्षात् कर्तृत्वं नास्ति, अपिशब्दस्य बिन्दुः इत्यर्थे तस्य कर्तृत्वं भवति इति वयं तत्र ह्यः चर्चितवन्तः। इदानीं द्वितीयः प्रश्नः एवमस्ति, तत्र सर्पिषः इति कथं षष्ठी विभक्ति भवति इति अस्ति। प्रश्नस्य आशयः एवमस्ति, सर्पिषः इत्यनेन सह तत्र किमस्ति? अपिशब्दः अस्ति। अपिशब्दस्य अत्र पदार्थद्योतकत्वम् अस्ति इति कृत्वा तत्र किं भवति? कर्मप्रवचनीयसंज्ञा अस्ति। कर्मप्रवचनीयसंज्ञा अस्ति चेत् तत्र अपि इत्यनेन योगे तत्र सर्पिषः इति शब्दस्य कथं षष्ठी विभक्ति भवितुमर्हति इति प्रश्नः। कारणं वयं जानीमः, कर्मप्रवचनीययुक्ते द्वितीया इति नियमः अस्ति। तर्हि किमर्थं द्वितीया, षष्ठी कथं प्रयुक्तः अत्र इति प्रश्नः। द्वितीया कथं नास्ति इति भिन्नः विषयः, तत्तु वयम् अनन्तरं चर्चां कुर्मः। प्रथमचर्चायाः विषयः अस्ति सर्पिषः इति किमर्थं षष्ठी तत्र इति प्रश्नः। तर्हि प्रश्नः अवगतः चेत् किञ्चित् सरलतया वयं तस्य उत्तरं प्रति गच्छामः। तत्र वाक्यमस्ति, सर्पिषः इति षष्ठी तु अपिशब्दबलेन गम्यमानस्य बिन्दोः अवयवावयभावसम्बन्धे इति वाक्यं। तस्य वाक्यस्य किञ्चित् विश्लेषणं कुर्मः वयं, पश्यामः। तत्र अपेः पदार्थद्योतकता इति विषयः तत्र अस्ति। अपेः पदार्थद्योतकता
इति तत्र विषयः। तर्हि कथं भवति इत्युक्ते तत्र पश्यामः, तत्र एवमस्ति, अत्र प्रश्नः एषः, प्रश्नः उपस्थापितः, अत्र षष्ठी कुतः प्रयुक्ता इति प्रश्नः। उत्तरम्, अत्र कर्मप्रवचनी तत्र आशंका, अत्र कर्मप्रवचनीयसंज्ञा अस्ति इत्यतः द्वितीयया खलु भाव्यम् इति प्रश्नः। इत्युक्ते तत्र द्वितीया भवितुम् अर्हति खलु इति। तर्हि तस्य इदानीं विवरणं पश्यामः। तत्र पश्यतु, सर्पिषः इति शब्दः, अत्र षष्ठी अस्ति। सर्पिषः इति शब्दस्य किमस्ति? षष्ठी अस्ति। षष्ठी सम्बन्धार्थे भवति। षष्ठी सम्बन्धार्थे भवति इत्युक्ते तस्य आशयः किमस्ति? सा विभक्ति तु सापेक्षा विभक्ति भवति। सापेक्षा इति वयं पश्यामः, यदा रामस्य इति वयं वदामः अथवा कृष्णस्य इति वयं वदामः, तर्हि तत्र एका अपेक्षा भवति। किम् इति एका अपेक्षा भवति। रामस्य कारण सम्बन्धः अस्ति। सम्बन्धः तु स्वस्वामिभावसम्बन्धः भवितुमर्हति, अवयवी-सम्बन्धः भवितुमर्हति, तत्र भिन्न तादृश अन्य सम्बन्धः भवितुमर्हति। तर्हि स्वाभाविकतया तत्र आकाङ्क्षा शान्ता न भवति। सर्पिषः इति षष्ठीश्रवणेन षष्ठीसापेक्षः तत्र प्रयोगः, अर्थः सापेक्षः। अर्थात् तत्र इतोपि कस्यचित् शब्दस्य प्रयोगेण विना अथवा पदार्थस्य प्रयोगेण विना तत्र आकाङ्क्षा शान्ता न भवति इति तस्य आशयः। तर्हि अत्र सर्पिषः इति पदस्य अर्थः, तत्र प्रयोगः तु अयं प्रयोगः सापेक्षः सर्पिषः। अतः सर्पिषः किम् इति प्रश्नः भवति। सर्पिषः किं? तत्र प्रश्नः, घृतस्य किं? घृतस्य इति वाक्यं, तर्हि घृतस्य इति शब्दः, घृतस्य किम् इति प्रश्नः, अथवा सर्पिषः किम् इति तत्र चेत् तत्र आकाङ्क्षया तत्र आकाङ्क्षा करणीया भवति। तत्र किमस्ति? तत्र आकाङ्क्षया बिन्दुः इति अर्थः लभ्यते। अर्थात् सर्पिषः किम् इति चेत् बिन्दुः इति आकाङ्क्षया लभ्यते। तर्हि अत्र सर्पिषः बिन्दुः इत्युक्ते उत्कण्ठा शान्ता भवति। अर्थात् या अपेक्षा आसीत् अस्माकं सर्पिषः किम् इति, सा आकाङ्क्षा अत्र नष्टा। किमर्थं? तत्र अर्थबोधः जातः, पूर्णतया अर्थबोधः जातः। सर्पिषः बिन्दुः इति अर्थबोधः जातः। तर्हि सर्पिषः बिन्दुः इत्युक्ते उत्कण्ठा शान्ता भवति। तदनन्तरम् अग्रे गच्छामः वयम्। अत्र किं दर्शयति तेन? अत्र तेन किं दर्शयति इत्युक्ते तत्र अपिशब्देन अत्र सर्पिषः नितान्तः अभावः तत्र दर्शयति। नितान्त अभावः, अत्यन्त दौर्लभ्यं दर्शयति, नितान्त अभावः दर्शयति। परं तत्र समस्या का अस्ति? प्रश्नः एषः, किं तत्र बिन्दु इति तु नास्ति एव, सः शब्दः तु न प्रयुक्तः अस्ति, तत्र केवलं किमस्ति? अपि इत्येव अस्ति खलु। परम् अत्र बिन्दुः इति शब्दस्तु नैव प्रयुक्तः खलु। तर्हि बिन्दोः दौर्लभ्यता इह अभ्युपगन्तव्या इति तस्य आशयः। अर्थात् बिन्दोः तद् दौर्लभ्यता वस्तुतः अत्र अभ्युपगन्तव्या। तर्हि किं भवति? अपिशब्देन बिन्दोः दौर्लभ्यते एव द्योत्यते। बिन्दोः इत्युक्ते घृतस्य सर्पिषः बिन्दोः दौर्लभ्यते, बिन्दुमात्रमपि तत्र नास्ति अथवा तावदेव अस्ति इति, एनिवे तत्र दौर्लभ्यमेव तत्र दर्शयति इति तस्य आशयः। पश्यतु, अत्र संभावनार्थे लिङ् अस्ति। संभावनायां लिङ् इति पूर्वमेव उक्तम्। अत्र स्यात् इति लिङ्लकारः, लिङ्लकारः संभावनायाम् अस्ति। संभावनायाम् अस्ति चेत् संभावना नाम किमस्ति? संभावना नाम उत्प्रेक्षा। संभावनायाः अर्थः नाम उत्प्रेक्षा इति। उत्प्रेक्षा इत्युक्ते उत्कटकोटिकशङ्का इति अस्ति। उत्कटकोटिशङ्का इति भवति तत्र। उत्कटकोटिकशङ्का इत्युक्ते तत्र तद्भवन्तः अलङ्काराचार्यः अहम् उक्तवान्, अलङ्कारशास्त्रादिषु यदा वयं पठामः तत्र एवं तत्र अस्ति। उत्प्रेक्षा इति तादृशीं शङ्कां दर्शयति, अर्थात् एतेन कारणेन एतत् स्यात् इति तत्र आशङ्कां दर्शयति। तर्हि अत्र संभावना अस्ति, आशङ्कां दर्शयति। तर्हि अत्र सर्पिषः बिन्दुः अपि स्यात्
इति अस्ति। तत्र बिन्दुः इति अपि न सम्पद्यते। बिन्दुः इति शब्दः अस्ति, तद् वस्तुतः अपि बिन्दुः इति अर्थः अस्ति, वस्तुतः शब्दः नास्ति। बिन्दुः इति अपि न सम्पद्यते। तर्हि किं भवति? तर्हि तर्हि कथं कथं तर्हि सर्पिषः षष्ठी इति चेत् अत्र कीदृशः सम्बन्धः अत्र अस्ति इति चेत् तत्र अत्र आह सर्पिषः इति षष्ठी अवयव अवयविभावे इति अस्ति। तत्र तत्र षष्ठी विभक्ति अवयवावयविभावे भवति। कारणं स्वस्वामिभावादिसम्बन्धः शेषः तस्मिन् द्योते षष्ठी विभक्ति भवति इति वयं जानीमः। यत्र यत्र अवयवावयविभावः अथवा स्वस्वामिभावः इत्यादि भवति तत्र षष्ठी विभक्ति भवति। तर्हि एतदेक चार्ट् द्वारा भवन्तः द्रष्टुं शक्नुवन्ति। पश्यतु, अत्र सर्पिषः अनन्तरं बिन्दुः इति अस्ति। तत्र अवयव अवयविभावसम्बन्धः अत्र भवति। तत्र एवमस्ति, सर्पिषः इति सर्पिः अत्र अवयवी, बिन्दुः तस्य अवयवः। तर्हि अत्र अवयव अवयविभावसम्बन्धेन अत्र षष्ठी विभक्ति भवति। सर्पिषः बिन्दुः इति तत्र अवयव अवयविभावेन तत्र सम्बन्धः भवति। तत्र पश्यतु, एतस्य किञ्चित् समन्वयं कुर्मः, किञ्चित् तत्र पायिण्ट्स्। अत्र बिन्दुः इति शब्दः नैव प्रयुक्तः। बिन्दुः इति शब्दः सर्पिषोऽपि स्यात् इत्यत्र नास्ति। तर्हि कथं तर्हि तदभावे तस्य अर्थः उच्यते इति प्रश्नः। तर्हि तस्य उत्तरं किमस्ति? यमेव हि अपिशब्दस्य पदार्थद्योतकता नाम इत्युक्ते भवताम् अग्रिमं वाक्यं पश्यतु। इदानीं भवतः तत्र एतस्मिन् टेक्स्ट् मध्ये एतदेव वाक्यमस्ति। इदानीं प्रथमवाक्यमस्ति सर्पिषः इति षष्ठी तु अपिशब्दबलेन गम्यमानस्य बिन्दोः अवयवावयविभावसम्बन्धे। एतस्य विवरणम् इदानीं कृतं मया। सर्पिषः इत्यत्र षष्ठी विभक्ति कथं भवति? अपिशब्दबलेन, अपि इति प्रयोगेण गम्यमानस्य बिन्दोः, बिन्दोः इति तत्र प्रयुक्तः नास्ति, बिन्दुः गम्यमानमस्ति। गम्यमानम् इत्युक्ते अंडर्स्टुड् अस्ति, तत् प्रयुक्तं नास्ति। तर्हि अपिशब्दबलेन गम्यमानस्य बिन्दोः अवयवावयविभावसम्बन्धः इत्युक्ते सर्पिषः बिन्दुः इति अत्र अवयव अवयविभावसम्बन्धः भवति इति इदानीं विवृतम्। एतदेव वस्तुतः इदानीं यद् प्रतिपादितं तदेव अपिशब्दस्य पदार्थद्योतकता। कथं पदार्थद्योतकता? पदार्थद्योतकता एवं भवति। तत्र पश्यतु, एतदेव मया उक्तं। तत्र कथं तर्हि तदभावे तस्य अर्थः उच्यते? इयमेव हि तस्य पदार्थद्योतकता। अत्र पदार्थः नाम स्पष्टतया सूत्रे पदार्थः नाम किमस्ति? अप्रयुज्यमानस्य पदस्य अर्थः। अप्रयुज्यमानस्य पदस्य अर्थः। अत्र किमस्ति? अप्रयुज्यमानपदं किमस्ति? बिन्दु। बिन्दु इति पदमस्ति। बिन्दुपदं किं दर्शयति? दौर्लभ्यं दर्शयति। सत्यमस्ति खलु? अरे जलस्य बिन्दुरपि नास्ति इति वयं वदामः, एक ड्राप् अपि नास्ति इत्युक्ते तस्य आशयः कः? एक बिन्दु नास्ति इति अर्थः नास्ति। अरे मम एक बिन्दु जलम् आवश्यकं, तन्नास्ति अत्र इति अर्थः नास्ति। बिन्दु इत्युक्ते तस्य कश्चन अर्थः भिन्नः। किं? दौर्लभ्यं दर्शयति। अरे मम तत्र गमनकाले एक बिन्दुमात्रं जलमपि न प्राप्तम् इत्युक्ते मम अपेक्षा आसीत् एक बिन्दु जलं, तत् न प्राप्तम् इति अर्थः नास्ति। तत्र बिन्दु इति शब्दस्य प्रयोगेण तत्र कम् अर्थं द्योतयति? तस्य दौर्लभ्यं द्योतयति। तत्र किमस्ति? बिन्दु इति पदं नास्ति, बिन्दु इति पदस्य अर्थः अस्ति दौर्लभ्यमिति। बिन्दु इति पदस्य अर्थः नाम लिटररी मीनिंग। तत्र किं वक्तुम् इच्छामः इति भवन्तः न पश्यति। बिन्दु इत्यस्य श्वः कोऽपि पृच्छति बिन्दु इति शब्दस्य कः अर्थः? दौर्लभ्यम् इति न वदतु। तथा बिन्दु इति शब्दस्य अर्थः दौर्लभ्यं न। बिन्दु इति पदस्य प्रयोगेण
कश्चन अर्थबोधः भवति, भावार्थः, सः दौर्लभ्यम् इति अस्ति। सः अर्थः दौर्लभ्यम् इति अस्ति। तदेव अत्र लिखितमस्ति। अत्र पदार्थः नाम अत्र अस्मिन् सूत्रे पदार्थः नाम किमस्ति? अप्रयुज्यमानस्य पदस्य, अत्र सर्पिषोऽपि स्यात् इत्यत्र बिन्दोः अर्थः दौर्लभ्यं हि पदार्थः पदार्थगता इति। तत्र तस्मादेव अत्र किमस्ति? अत्र इयमेव दौर्लभ्यता अभिना तत्र किं भवति? अभिना प्रयुज्यते, अभिना तत्र तत्र दर्शयति इत्यर्थः तस्य। तस्य एतत् द्योतकत्वम् इति, अपिशब्दस्य द्योतकत्वम् इति। इयमेव पदार्थद्योतकता इति। पदार्थस्य पदार्थं द्योतयति, अत्र अनेन पदार्थं द्योतयति केन? एतेन एतेन अपि इत्यनेन। तर्हि एतदेव द्वितीयं वाक्यम्, इयमेव हि अपिशब्दस्य पदार्थद्योतकता इति। अर्थात् पदेन विना अथवा पदं विना, पदस्य प्रयोगं विना कस्यचित् अर्थस्य बोधकत्वम्, अन्यथा द्योतकत्वम् अत्र अस्ति। बिन्दुः इति शब्दः तस्य प्रयोगेण विना तत्र किं भवति? अप्रयुक्तेन बिन्दुशब्देन, बिन्दुशब्दः अप्रयुक्तः बिन्दुशब्दः, परन्तु तस्य आशयः अर्थः दौर्लभ्यम् अपि इत्यनेन द्योतयति अत्र इति तस्य आशयः। इदानीम् अन्तिमः विषयः अत्र, अर्थात् इदानीं प्रथमविषयः जातः, तस्या एव विषयभूते भवने इति विषयः चर्चितः। द्वितीयः विषयः अत्र षष्ठी तु किमर्थं नास्ति इति, न षष्ठी तु किमर्थम् अस्ति इति विषयः चर्चितः। तृतीयं तु अपिशब्दस्य पदार्थद्योतकत्वं कथमस्ति इति दर्शितम्। इदानीं तत्र अन्तिमः विषयः अत्र किमस्ति? अत्र कर्मप्रयोजनीयसंज्ञा। वस्तुतः पूर्वोक्तविषयः किञ्चित् किञ्चित् भिन्नप्रकारेण पृष्टः। प्रथमप्रश्नः आसीत् षष्ठी कथम् इति अस्ति। द्वितीयः अत्रत्य प्रश्नः अस्ति द्वितीया किमर्थं न इति अस्ति। षष्ठी केन आधारेण तत्र षष्ठी भवति इति प्रथमः प्रश्नः आसीत्। तत्र वयम् उक्तवन्तः अवयव अवयवी सम्बन्धेन भवति इति वयम् उक्तवन्तः। इदानीन्तन प्रश्नः अस्ति तत्र द्वितीया किमर्थं न इति प्रश्नः। द्वितीया किमर्थं न इति प्रश्नः जातः। तर्हि तस्य उत्तरं तत्र इदानीं प्रतिपाद्यते। तत्र किमस्ति पश्यतु। तत्र द्वितीया कस्मात् अपि तत्र एवमस्ति। तत्र तर्हि सर्पिषः इत्यत्र द्वितीया कस्मात् न इति अपिनायोगात् इति प्रश्नः। अर्थात् तत्र एवमस्ति, अपिनायोगः कस्मात् न, तत्र अपिशब्देन योगः अस्ति खलु तत्र, तर्हि कथं तत्र द्वितीया न भवति इति प्रश्नः भवति। तर्हि तत्र प्रश्नस्य उत्तरमस्ति द्वितीया तु अत्र न प्रवर्तते। किमर्थं? सर्पिः इत्यस्य योगः अपिशब्देन गम्यमानेन बिन्दुना इति, बिन्दुना न तु अपिना इति अस्ति तत्र। अर्थात् तत्र तदेव टेक्स्ट् मध्ये उक्तमस्ति, भवन्तः द्रष्टुं शक्नुवन्ति। द्वितीया तु न इह प्रवर्तते। किमर्थं न प्रवर्तते? सर्पिषः, सर्पी इति शब्दस्य केन सह योगः? अपिशब्देन न, अपिशब्देन गम्यमानेन बिन्दुना सह अस्ति। अर्थात् गम्यमानेन बिन्दुना सह अस्ति, न तु साक्षात् अपिशब्देन सह। अपिशब्दस्य तु सम्बन्धः केन सह अस्ति? स्यादित्यनेन सह अस्ति। अपिशब्दस्य सम्बन्धः स्यादित्यनेन सह अस्ति। तर्हि साक्षात् सर्पिषः इत्यस्य तत्र केन सह सम्बन्धः नास्ति? अपि इत्यनेन सम्बन्धः नास्ति। तत्र गम्यमानेन, गम्यमानेन इति तत् अहं बहुवारं तत्र उक्तवान् अस्मि। यः शब्दः गम्यमानः, गम्यमानः इति अंडर्स्टूड इति तत्र अवबोधः भवति, तेन सह अस्ति। तस्मात् तत्र किं भवति? अतः तत्र न द्वितीया। अत्र कर्मप्रयोजनीयसंज्ञा अस्ति चेदपि अत्र द्वितीया तु न भवति। एवं तत्र द्वितीयायाः प्रयोगः न भवति। अपिशब्दस्य कर्मप्रयोजनीयसंज्ञायाः
तत्र अपिशब्दस्य कर्मप्रवचनीयत्वेपि तत्र किं नास्ति, सर्पिषः इत्यस्मात् द्वितीया न भवति। किमर्थम् इत्युक्ते सर्पिषः इत्यनेन सह अपिशब्दस्य साक्षात् सम्बन्धः नास्ति इति तस्य आशयः इति। तर्हि अन्ततो गत्वा तर्हि एकः विषयः तत्र भवति, किमस्ति तत्र, तर्हि कर्मप्रवचनीयसंज्ञाविधानेन कः लाभः अत्र इति प्रश्नः। तर्हि यदि कर्मप्रवचनीयसंज्ञायाः द्वितीयाविधानं फलं नास्ति तर्हि कस्मात् इह कर्मप्रवचनीयसंज्ञा इति अन्तिमः प्रश्नः। कर्मप्रवचनीयसंज्ञायाः यदि तत्र कोऽपि लाभः नास्ति, तत्र सम्बन्धः एव नास्ति, तत्तु न भवति। तस्मात् तस्य उत्तरमस्ति तत्प्रयोजनं तु उपसर्गसंज्ञाबाधात् षत्वनिवृत्तिः इति। अर्थात् तत्र कथं भवति, अपि इति अस्ति, अपि इत्यनेन सह तत्र स्यात् इति शब्दः भवति। स्यात् इति शब्दः भवति चेत् तत्र किं भवति, कर्मप्रवचनीयसंज्ञा भवति। कर्मप्रवचनीयसंज्ञा भवति इति कृत्वा तत्र किं भवति, पश्यतु, अपि स्यात् इति अस्ति खलु। अपि अपि इति अस्ति, अपि इति अस्ति, तदनन्तरं स्यात् इति अस्ति। तर्हि अत्र अहं पूर्वमेव उक्तवान्, अत्र यदि कर्मप्रवचनीयसंज्ञा नास्ति तर्हि उपसर्गसंज्ञा तु भवत्येव। यदि उपसर्गसंज्ञा भवति तर्हि तत्र एतदपि अहम् उक्तवान्, तत्र पूर्वं किं सूत्रमस्ति, अनुपसर्गत्वात् नश्यः इति। अर्थात् पूर्वमेव उक्तवान्, यदा वयम् आरम्भे एव तं विषयं चर्चितवन्तः, उपसर्गप्रादुर्भ्याम् अस्तिर्यच् परः इति सूत्रम्। उपसर्गप्रादुर्भ्याम् अस्ति यच् परः इति सूत्रेण अत्र सकारस्य स्थाने षकारः भवितुमर्हति स्म। परन्तु अत्र किं नास्ति, अत्र कर्मप्रवचनीयसंज्ञा अस्ति अपिशब्दस्य। तस्मात् कर्मप्रवचनीयसंज्ञया उपसर्गसंज्ञायाः बाधा भवति। बाधा भवति इति कृत्वा तत्र पुनः किं नास्ति, तत्र तस्मात् तत्र पुनः किं न भवति, षत्वं न भवति। षत्वं न भवति चेत् अपिष्यादित्येव तत्र भवति इति एतस्य कथनस्य आशयः। तेन एतावदेव तत्र एतस्मिन् विषये वक्तव्यमस्ति। वयं पुनः अग्रे गच्छामः। इदानीं भवन्तः सर्पिषोऽपि स्यात् इति विषये किञ्चित् ज्ञातवन्तः स्युः। तर्हि पुनरेकवारं वयं तत्र टेक्स्ट् पूर्णं पठित्वा वयम् अग्रे गच्छामः। एतदेव अनुपसर्गत्वात् न शः इति इदानीं प्रतिपादितं। तदनन्तरं पुनः पश्यतु, सम्भावनायां लिङ्, तस्याः सम्भावनायाः एव विषयभूते भवने कर्तृदौर्लभ्यप्रयुक्तं, तत्र दौर्लभ्यं द्योतयन् अपिशब्दः, तत्र कर्तृदौर्लभ्यप्रयुक्तं दौर्लभ्यं द्योतयन् अपिशब्दः स्यादित्यनेन सह सम्बध्यते। सर्पिषः इति षष्ठी तु अपिशब्दबलेन गम्यमानस्य बिन्दोः अवयव अवयविभावे इति द्वितीयः विषयः। कथं षष्ठी इति, तृतीयविषयः इयमेव हि अपिशब्दस्य पदार्थद्योतकता नाम, तदपि उक्तं। द्वितीया तु न इह प्रवर्तते, तदपि चर्चितं। किमर्थं द्वितीया न प्रवर्तते, सर्पिषः बिन्दुना योगः न तु अपिना इत्युक्तत्वादिति। सर्पिषः बिन्दुना योगः न तु अपिना, अपिशब्देन सह न। सर्पिषः बिन्दुना सह योगः भवति, न तु अपिना इत्युक्तत्वात् इति। एतावत् कस्य विवरणमस्ति, सर्पिषोऽपि स्यात् इत्यस्य विवरणम् एतदस्ति। एतावत् तस्य विवरणं कृत्वा इदानीं वयम् अस्माकं प्रकृतम् अनुसरामः। तत्र अग्रिमः विषयः अस्ति, तत्र अग्रिमचर्चाविषयः तत्र किमस्ति, संभावना इति अर्थः। अपि पदार्थसंभावना इति अस्ति खलु सूत्रं। तत्र अपि पदार्थसंभावना अन्वसर्गगर्हासमुच्चयेषु इति अस्ति। तर्हि तत्र पदार्थे इत्यस्य विवरणं तत्र अभवत्। तर्हि अग्रिमं विवरणमस्ति संभावना इत्यस्य।
संभावना इत्युक्ते अत्र अस्माभिः पूर्वमेव चर्चितं संभावना नाम शक्त्युत्कर्षः इति। यदा अपि इत्यनेन कस्यचित् शक्त्युत्कर्षं दर्शयति तत्रापि अपि इत्यस्य कर्मप्रवचनीयसंज्ञा भवति इति तस्य आशयः। तत्र पश्यतु, अत्र उदाहरणमस्ति अपि स्तूयात् विष्णुम् इति उदाहरणमस्ति। संभावनं संभावनं शक्त्युत्कर्ष पश्यतु, शक्त्युत्कर्षम् आविष्कर्तुम् अत्युक्तिः इति। तत्र किमस्ति? संभावनम् इत्युक्ते शक्त्युत्कर्षं, शक्तेः उत्कण्ठता अथवा तत्र किं वदामः, तत्र महत्त्वम् आधिक्यं तद् दर्शयितुं तत्र किं भवति, आविष्कर्तुम् अत्युक्तिः इति अस्ति। तर्हि कथम् अत्र अस्ति? तत्र एवमस्ति, अपि स्तूयाद् विष्णुम् इति उदाहरणम्। अपि स्तूयाद् विष्णुम् इत्यस्य कः आशयः? तत्र एतदस्ति, तत्र वयं पश्यामः। अपि स्तूयाद् विष्णुं संभावने तत्र पश्यतु, संभावनपदं व्याजष्टे संभावनम् इत्यतः तत्र पश्यतु कथं संभावनं भवति। अत्र अत्र अपि स्तूयाद् विष्णुम् तस्य अर्थः तु तस्य आशयः तु केवलमेवस्ति, भवान् विष्णुः स्तुतिं कर्तुं शक्नोति वा इति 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 तस्य प्रश्नः इव अस्ति। तस्य अर्थः विष्णोः स्तुतिं कथं करोति इत्येव। तस्य आशयः कः? वाक्यस्य आशयः नाम एवमस्ति, अर्थात् विष्णुः नाम कीदृशः अस्ति? विष्णोः शक्तिं दर्शयति, औत्कटत्वं दर्शयति। तत्र सः अवाङ्मानसगोचरः, अवाङ्मनसगोचरः इति अस्ति। तत्र एवं पश्यतु, एतद् बालमनोरमायाम् अवाङ्मनसगोचरं विष्णुम् अपि स्तूयात् इति वाक्यं पूर्णमेवमस्ति। तत्र विष्णुम् अपि स्तूयात् इत्यस्य, अपि स्तूयात् विष्णुम् इत्यस्य तत्र विष्णुम् इत्यनेन सह तत्र एकं वाक्यम् अस्माभिः योजनीयमस्ति। कीदृशं पदम्? अवाङ्मनसगोचरम् इति अस्ति। वाचा मनसा वा गोचरः नास्ति, ततोपि उपरि अस्ति विष्णुः। तर्हि विष्णोः शक्त्युत्कर्षम् अत्र दर्शयति। अवाङ्मनसगोचरः इति अस्ति। तत्र मनसा अथवा वचसा च एतस्य विवरणं कर्तुं न शक्यते, स्तवनं कर्तुं न शक्यते, तादृशः अस्ति। स्तोतुं शक्त इत्यर्थः। तत्र पश्यतु, अत्युक्तिरियम् इति भवा इत्युक्ते तादृशस्य विष्णोः किं भवति, स्तवनं कर्तुं केनापि न शक्यते। तर्हि तत्र अत्युत्कर्षं दर्शयति। किम् अपि अवाङ्मनस विष्णुम् अवाङ्मनसगोचरं विष्णुं स्तूयात् इति। तदेव पश्यतु, अत्र वाक्यं दत्तमस्ति, अवाङ्मनसगोचरस्य विष्णोः केनापि स्तोतुम् अशक्यत्वात् इति। अत्र विष्णोः अवाङ्मनसगोचरत्वस्य शक्त्युत्कर्षं दर्शयति अपि शब्देन। अपि स्तूयाद् विष्णुम् इत्यनेन तत्र किं भवति? विष्णुः वच वाङ् मनः इत्यादिभ्यः अगोचरः भवति। तर्हि तादृशस्य विष्णोः वचसा कथं स्तुतिं कर्तुं शक्नोति इति तस्य आशयः। इत्युक्ते तत्र संभावनमेव तत्र एतदस्ति। संभावनार्थं तत्र द्योतयति इति कृत्वा अपिशब्दस्य तत्र किं भवति? अपिशब्दस्य कर्मप्रवचनीयसंज्ञा भवति। अपिशब्दस्य कर्मप्रवचनीयसंज्ञाबलेन तत्र किम्? अत्र विषयः, अत्रापि द्वितीयः विषयः नास्ति। कर्मप्रवचनीययुक्ते द्वितीया इति विषयः तु अत्रापि नास्ति। अत्रापि षत्वनिवारणं भवति। तत्र कर्मप्रवचनीयसंज्ञा भवति इति कृत्वा किं भवति? उपसर्गसंज्ञा न भवति। उपसर्गसंज्ञा नास्ति इति कृत्वा उपसर्गा सुनोति, सुवति, स्यति, स्तौति, स्तोपति इत्यादि सूत्रेण तत्र किं न भवति? तत्र षत्वं न भवति। षत्वं न भवति। तदेव तत्र इति। तत्र कर्मप्रवचनीयत्वेन उपसर्गत्वबाधात् उपसर्गा सुनोति इति षत्वं न इति अस्ति। तत्र षत्वं न भवति इति तस्य आशयः। अत्रापि द्वितीयः विषयः नास्ति। यदा सर्पिषोऽपि स्यादिव, सर्पिषोऽपि स्यात् इत्यत्रापि द्वितीया नासीत्, तत्रापि षत्वनिवारणमासीत्, षत्वं न भवति इति। अत्रापि एवमेवमस्ति। अत्रापि कर्मप्रवचनीयत्वेन उपसर्गत्वबाधात् पुनः तत्र किं न भवति?
षत्वं न भवति इति उक्तं। तर्हि द्वितीयः अर्थः, द्वितीये अर्थे सम्भावनार्थे अपि इत्यस्य प्रयोगः कथं भवति इति एतस्य आशयः। तृतीयः विषयः अस्ति अन्वसर्गः। अन्वसर्गः नाम कामचारानुज्ञा इत्यर्थः। अन्वसर्गः नाम कामचारानुज्ञा। तत्र एकम् उदाहरणं दत्तमस्ति। तत्र किम् उदाहरणं दत्तमस्ति? अपि स्तुहि, अपि स्तुहि इति वाक्यमस्ति। तत्र तस्य आशयः एवमस्ति, अपि पश्यतु, एकैकस्य भाषायाः प्रयोगे तत्र एकैकं वैशिष्ट्यं भवति। तद् भाषायाः, एकैकस्य भाषायाः स्वभावः, क्यारेक्टरिस्टिक् इति वयं वदामः, तदस्ति। तर्हि अत्र एवमस्ति, अपि स्तुहि इति शब्दस्य आशयः एवमस्ति, यदि भवान् स्तुतिं कर्तुम् इच्छति करोतु, न इच्छति मा करोतु इति अपि स्तुहि इत्यस्य आशयः। तदेव कामचारानुज्ञा इत्युच्यते। कामचारानुज्ञा इत्यस्य आशयः नाम एवमस्ति, पश्यतु, स्तुहि वा त्वं स्तुहि अथवा न, यथेष्टं कुरु इत्यर्थः। कारणं तत्र अस्ति अन्नवसर्गः कामचारानुज्ञा इति। तत्र गर्ह तत्र एवमस्ति, तत्र अन्नवसर्गः कामचारानुज्ञा, तत्र भवन्तः इच्छानुसारं कुर्वन्तु इति आशयः। तर्हि वाक्यस्य अर्थः कः? वाक्यस्य अर्थः एवं भवति, किं भवति? स्तुहि वा न वा, यथेष्टं करोतु, यथेष्टं कुरु इति तस्य वाक्यस्य आशयः। तर्हि अत्र कामचारानुज्ञा अस्ति। कामचारानुज्ञा अस्ति इति कृत्वा तत्र किं भवति? अपि इत्यस्य कर्मप्रवचनीयसंज्ञा भवति। कर्मप्रवचनीयसंज्ञा भवति इति कृत्वा अत्रापि एवमेवं भवति, एवमेवं भवति। अपि इति अस्ति, अनन्तरं स्तुहि इति अस्ति। तत्र किं भवति? अत्र सकारस्य कर्म, अत्र अपि इत्यस्य कर्मप्रवचनीयसंज्ञा, कर्मप्रवचनीयसंज्ञा अस्ति इति कृत्वा उपसर्गसंज्ञा नास्ति, उपसर्गसंज्ञा नास्ति इति कृत्वा अत्र सकारस्य षत्वं न भवति। उपसर्गः सुनोति सुवति इति सूत्रेण जायमानः विधीयमानः, तत्र विधीयमानं षत्वम् अत्र न भवति इति एतस्य आशयः। तर्हि अन्वसर्गः इति अग्रिमः विषयः अपि समाप्तः। तत्र पुनः अन्तिमः विषयः अस्ति गर्ह। अन्वसर्ग अन्तिमः न, अन्तिमात् पूर्वतनमस्ति गर्ह। गर्ह इत्युक्ते, गर्ह इत्युक्ते किमस्ति? निन्दा, निन्दा अस्ति, निन्दां करोति। यदा धिक् देवदत्तं, धिक् इति निन्दावाचकशब्दः, धिक् देवदत्तम् अपि स्तूयात् वृषलम् इति अस्ति। तस्य आशयः कः? अपि स्तूयात् वृषलम् इति कस्यचित् वृषलस्य भवान् किं करोति? वृषलस्य निन्द्यत्वमस्ति। कश्चन तादृशः असभ्यव्यवहारी इति। तत्र वृषलः इत्युक्ते यः अयोग्यः असभ्यव्यवहारं यः करोति सः तादृशः इत्यर्थे वृषलशब्दस्य प्रयोगः। तत्र एवमस्ति, वृषलस्य निन्द्यत्वात् तस्तुतेः निन्द्यत्वं गम्यमानम् अपि शब्दः द्योतयति। तत्र किमपि गम्यमानं निन्द्यत्वमस्ति। अत्र किं निन्द्यत्वं? वृषलः निन्द्यः, वृषलः निन्द्यः, तस्य स्तुतीकरणं नाम निन्द्यमस्ति। तर्हि तदेव तत्र दर्शयति, अपि स्तूयाद् वृषलम् इति। अपि स्तूयाद् वृषलम् इति इत्युक्ते यदा भवान् किं करोति इति, अर्थात् तस्य भवतः हाहाकारं करोति, धिक्कारं करोति, अर्थात् वृषलस्य स्तुतिं करोति, तद् योग्यम् आचरणं नास्ति, योग्यम् आचरणं नास्ति इति कृत्वा तत्र गर्हा प्रकाशिता भवति, गर्हा तत्र दर्शयति इति गर्हार्थे तत्र प्रयोगः। अपि स्तूयात्, अपि किं वदति तत्र अपि स्तूयात् वृषलम् इति। अपि स्तूयात् वृषलम् इति, वृषलस्य निन्द्यत्वं तत्स्तुतेः च निन्द्यत्वं गम्यमानं, तत्र अपि शब्दः तत्र निन्द्यत्वं द्योतयति। धिग्देवदत्तम् इति तदनुवादः। तस्यैव तद् दर्शयितुमेव धिग्देवदत्तम् इति दत्तं। धिग्देवदत्तम् इति तस्य विवरणमस्ति, अनुवादः अस्ति। धिग्देवदत्तम् इत्युक्ते तत्र धिक्कारं करोति, तस्य निन्दत्वं दर्शयति। तर्हि गर्हा इति विषये, गर्हा इत्यर्थे अभिशब्दस्य तत्र कर्मप्रवचनीयसंज्ञा समान एव विषयः अत्रापि। अपि
स्तूयादिति अपि स्तूयादिति अत्रापि एवमेवं भवति। यदा अपि स्तुहि इव स्तूयादित्यत्रापि सकारस्य षकारः भवितुम् अर्हति स्म उपसर्गसंज्ञाबलेन, परन्तु कर्मप्रयोजनीयसंज्ञया उपसर्गसंज्ञायाः बाधः, तस्मादत्र किं न भवति, सकारस्य स्थाने षकारः षकारादेशः न भवति इति तस्य आशयः। इति उक्त्वा वयं पुनः अग्रे गच्छामः। अन्तिमः अर्थः अस्ति तत्र। कः अर्थः? समुच्चयः इत्यर्थः। समुच्चयः समुच्चयः अर्थे उदाहरणमस्ति अपि सिञ्च अपि स्तुहि इति तत्र वाक्यम्। अपि सिञ्च अपि स्तुहि इति वाक्यमस्ति। तत्र किमस्ति? तत्र भवान् सेचनमपि करोतु, अभिषेकमपि करोतु, तत्र स्तवनमपि करोतु इति। किं किमस्ति? सेचनमपि करोतु, अनन्तरं स्तुतिमपि करोतु इति अस्ति। तत्र पश्यतु, तत्र अपि द्वयेन, अपि द्वयमस्ति अत्र। अपि सिञ्च अपि स्तुहि इति द्विवारं तत्र अपि शब्दस्य प्रयोगः। तर्हि अपि द्वयेन मिलितेन समुच्चयद्योतनात् प्रत्येकं कर्मप्रवचनीयात् उभयत्रापि षत्वाभावः। उभयत्रापि अपि सिञ्च इत्यत्रापि कर्मप्रवचनीयसंज्ञा अस्ति, अपि स्तुहि इत्यत्रापि कर्मप्रवचनीयसंज्ञा अस्ति, कारण समुच्चयः अस्ति तत्र। तस्मात् तत्र किं भवति? सिञ्च स्तुहि च इत्यर्थः। तत्र अपि सिञ्च अपि स्तुहि इत्यस्य आशयः कः? त्वं सिञ्च स्तुहि च इति तत्र द्वयोः तत्र समुच्चयार्थः आगतः। तत्र किमस्ति? तत्र अपि द्वयेन मिलितेन समुच्चयद्योतनात्, तत्र समुच्चयद्योतनाय तत्र द्विवारम् अपि शब्दस्य प्रयोगः, अन्यथा समुच्चयस्य द्योतनं न भवति। तर्हि अपि सिञ्च अपि स्तुहि इति द्विवारं तत्र किमर्थं? समुच्चयद्योतनाय भवति, प्रत्येकं कर्मप्रवचनीयत्वात्। अर्थात् अपि सिञ्च इत्यत्र अपि शब्दस्यापि कर्मप्रवचनीयसंज्ञा अस्ति, अपि स्तुहि इत्यत्रापि कर्मप्रवचनीयसंज्ञा अस्ति इति तत्र उभयत्रापि तस्मात् षत्वाभावः। अन्यथा यदा अपि इत्यस्य एकत्रैव कर्मप्रवचनीयसंज्ञा भवति तर्हि अपरत्र षत्वं भवति। तस्मादेव तत्र स्पष्टमुक्तम्, उभयत्रापि कर्मप्रवचनीयसंज्ञा अस्ति, अनन्तरं तत्र षत्वाभावः भवति। सिञ्च स्तुहि च इति तस्य अर्थः। एवम् एतत् इदानीम् एतस्य विवरणम् अत्र सम्पद्यते। पूर्णं किञ्चित् दीर्घं एकस्यापि ध्वनिः आयाति। कृपया मैक् आफ्। इदं सूत्रम् इदानीम् अत्र सम्पन्नं। वयम् एकवारं पश्यामः। अपि पदार्थसम्भावनान्वसर्गगर्हासमुच्चयेषु येषु द्योत्येषु अपि उक्तसंज्ञः स्यात्, सर्पिषः अपि स्यात्, अनुपसर्गत्वात् नश्यः, संभावनायां लिङ् तस्य एव विषयभूते भवने कर्तृदौर्लभ्यप्रयुक्तं दौर्लभ्यं द्योतयन् अपिशब्दः स्यादित्यनेन सह सम्पद्यते। सर्पिषः इति षष्ठी तु अपिशब्दबलेन गम्यमानस्य बिन्दोः अवयवावयविभावसम्बन्धे इयमेव हि अपिशब्दस्य पदार्थद्योतकता नाम। द्वितीया तु नैह प्रवर्तते। सर्पिषः बिन्दुना योगः न तु अपिना इत्युक्तत्वात् अपि स्तूयाद् विष्णुं संभावनं शक्त्युत्कर्षमाविष्कर्तुम् अत्युक्तिः। अपि स्तुहि अन्वसर्गः कामचारानुज्ञा दिग्देवदत्तम् अपि स्तूयाद् वृषलं गर्ह आपे अपि सिञ्च अपि स्तुहि समुच्चये इति इदं दीर्घं सूत्रं। मिनिमं न्यूनातिन्यूनम् एकघण्टा सार्ध एकघण्टा विवरणं जातमेतस्य सूत्रस्य विषये। इदानीं वयम् अग्रे गच्छामः। कालाध्वनोः अत्यन्तसंयोगे इति अग्रिमः अस्माकं चर्चाविषयः। तत्र पश्यामः। उपपदद्वितीयः विषयः अनुवर्तते।
उपपदद्वितीयविषयः पुनः अनुवर्तते। अत्र कानिचन उदाहरणानि आदौ दत्तमस्ति, भवन्तः पश्यन्तु। मासं मङ्गलोत्सवः, सप्ताहम् अधीते, मासं गुडधानाः, योजनं कुटिला नदी, योजनं कुटिला नदी, तदनन्तरं योजनं पठति, तदनन्तरं योजनं पर्वतः इति कानिचन वाक्यानि अत्र दत्तानि सन्ति। पुस्तके भिन्न उदाहरणानि सन्ति, कानिचन उदाहरणानि पुस्तके अपि सन्ति। तर्हि तत्र सर्वत्र मासम् इति द्वितीया, सप्ताहम् इत्यत्र द्वितीया, पुनः योजनम् इत्यत्र द्वितीया, अत्र सर्वत्र द्वितीया दृश्यते। एतस्मिन् विषये इदं सूत्रमस्ति, कालाध्वनोः अत्यन्तसंयोगे इति तत्र सूत्रमस्ति। कालाध्वनोः अत्यन्तसंयोगे इति द्विपदं सूत्रमस्ति। कालाध्वनोः अत्यन्तसंयोगे इति द्विपदं सूत्रं, तत्र कालश्च अध्वा च, कालश्च अध्वा च तयोः इतरेतरयोगद्वन्द्वः समासः भवति। तदनन्तरं पुनः कालाध्वानौ इति भवति, तयोः इत्यर्थे कालाध्वनोः इति सप्तमी बहुवचनम्। अत्यन्तसंयोगे इति अन्तः, अन्तः नाम विच्छेदः। अत्यन्तशब्दस्य विवरणं पश्यामः। अन्तः नाम किं भवति? विच्छेदः। तम् अतिक्रान्तः अत्यन्तः इति। अन्तम् अतिक्रान्तः अत्यन्तः इति वयम् अत्यन्तशब्दस्य प्रयोगम्, अर्थात् तत्र तस्य अत्यन्तश्च असौ संयोगः अत्यन्तसंयोगः। अत्यन्त इत्युक्ते तस्य आशयः कः? विच्छेदः न भवति संयोगे, अर्थात् निरन्तरता भवति। यत्र नैरन्तर्यं दर्शयति अत्यन्तसंयोगः नाम तदेव, स एव। तत्र मध्ये ब्रेक् नास्ति इति अत्यन्तसंयोगः इति। तर्हि अन्तः विच्छेदः, तम् अतिक्रान्तः अत्यन्तः, अत्यन्तश्च असौ संयोगः अत्यन्तसंयोगः, तस्मिन् इति अत्यन्तसंयोगे इति तस्य विवरणमस्ति। तत्पुरुषगर्भकर्मधारयः भवति तत्र, तत्पुरुषगर्भकर्मधारयः, कारणं प्रथमं तु तत्पुरुषः अस्ति। तत्र तम् अतिक्रान्तः, अत्र अन्तम् अतिक्रान्तः इति अत्यन्तः इति तत्पुरुषः। अत्यन्तश्च अत्यन्तश्च असौ संयोगः इति अत्यन्तसंयोगः इति कर्मधारयः। तर्हि तस्मादेव अत्र समासः षष्ठी तत्र तत्पुरुषगर्भकर्मधारय समासः भवति अत्र। अनन्तरं तस्य सप्तमी एकवचनं तस्मिन् इति अत्यन्तसंयोगे इति भवति। द्वितीया इति अनुवर्तते। द्वितीया इति तु कर्मणि द्वितीया इति सूत्रात् द्वितीया इति तु अनुवर्तते, अनभिहिते इति अस्ति। तर्हि तत्र एवमस्ति, कालवाचकशब्देभ्यः अध्ववाचकशब्देभ्यः मार्गवाचकशब्देभ्यः द्वितीया विभक्तिः भवति कस्मिन् अर्थे गम्यमाने? अत्यन्तसंयोगे गम्यमाने इत्यर्थः। अत्यन्तसंयोगाय गम्यमाने इति तत्र कालशब्देभ्यः अध्वशब्देभ्यः द्वितीया विभक्तिः भवति, तत्र अत्यन्तसंयोगः भवति चेत् इति तस्य आशयः। पश्यामः वयं तस्य कथं विवरणं कुर्मः इति। कालाध्वनोः अत्यन्तसंयोगे सूत्रार्थः इह द्वितीया स्यात् इति कौमुदी। इह द्वितीया स्यात्, तत्र पश्यतु, अध्वा नाम मार्गः, कालस्य अध्वनश्च गुणेन क्रियया द्रव्येण च निरन्तरसंयोगे गम्ये कालस्य अध्वनश्च द्वितीया भवति। अर्थात् कथमस्ति? कालस्य अध्वनः च गुणेन क्रियया द्रव्येण च, कालस्य अध्वनश्च गुणेन
क्रियया द्रव्येण च यत्र निरन्तरसंयोगः भवति कालस्य अध्वरस्य द्वितीया भवति। एवं च गुण क्रिया द्रव्यैः कालस्य संयोगे त्रीणि उदाहरणानि, अध्वनः संयोगे त्रीणि उदाहरणानि च सम्भवन्ति। यदा आहत्य 1 2 3 4 5 6 तर्हि तत्र एवमस्ति। प्रथमम् उदाहरणं गुणः, द्वितीयम् उदाहरणं क्रिया, तृतीयम् उदाहरणं द्रव्यम्। अत्र कालवाचकः अस्ति मासं, सप्ताहं, मासं। मार्गवाचकस्य अध्ववाचकस्य अस्ति प्रथमं तत्र गुणवाचकः, द्वितीयं तु तत्र क्रियावाचकः, तृतीयं तु तत्र किं भवति द्रव्यवाचकः। इति गुण द्रव्य क्रिया इति तत्र भवति। तर्हि तत्र पश्यतु एकैकस्य उदाहरणस्य वैशिष्ट्यं पश्यामः। मासं मङ्गलोत्सवः। अस्माकं सिद्धान्तकौमुद्यां यद् उदाहरणमस्ति तत् वयं पश्यामः। मासं मङ्गलोत्सवः इति एकमासपर्यन्तं प्रतिदिनं तत्र मध्ये ब्रेक् नास्ति, मध्ये विच्छेदः नास्ति इति तस्य आशयः। अत्र माङ्गल्यं नाम गुणः अस्ति। मङ्गलोत्सवः नाम माङ्गल्यं विषयः। माङ्गल्यं नाम गुणः अस्ति। माङ्गल्येन निरन्तरसंयोगः मासस्य। अतः मासात् द्वितीया प्रकृतसूत्रेण, अनेन सूत्रेण किं भवति, मासशब्दात् द्वितीया विभक्तिः भवति। इत्युक्ते तस्य अर्थः कः? तस्य अर्थः एवं भवति, किं मासे एकं दिनम् अपि अनपहाय मङ्गलोत्सवः इत्यर्थः। अर्थात् प्रतिदिनं तत्र मङ्गलोत्सवः भवति इति तस्य कथनस्य आशयः। द्वितीयम् उदाहरणं, तर्हि तत्र गुणवाचकत्वम् अर्थात् गुणसम्बन्धः अर्थं कालवाचकशब्दस्य। सप्ताहमधीते, सप्ताहमधीते इत्यत्र पश्यतु, तत्र अधीते इति क्रिया, अध्ययनक्रिया अस्ति। तत्र किमस्ति, क्रियासंयोगः, क्रियया सह निरन्तरसंयोगः। इत्युक्ते अध्ययनक्रियया निरन्तरसंयोगः सप्ताहस्य। अतः प्रकृतसूत्रेण द्वितीया विभक्ति भवति। अत्र प्रकृतसूत्रेण अत्र द्वितीया विभक्ति भवति। तस्य आशयः किमस्ति, सप्ताहे एकमपि दिनम् अनपहाय पठति इत्यर्थः। अर्थात् सप्ताहे एकदिनमपि वर्गं न आगच्छति इति नास्ति, प्रतिदिनं पठति इत्यर्थः। अतः तत्र एकदिनमपि अनपहाय पठति इत्यर्थः। तत्र यदि प्रतिदिनं न करोति तस्य भिन्नः प्रयोगः अस्ति। तत्र तु तत्र तृतीया विभक्ति भवति। यदा प्रतिदिनं नास्ति, मासमधीतः इत्यपि प्रयोगः अस्ति, मासेन अधीतः इत्यपि प्रयोगः अस्ति। तत्र भेदः अस्ति। तत्तु वयं तृतीया विभक्ति यदा आगच्छति तदा अहं तस्मिन् विषये अधिकं विवरणं करिष्यामि। अत्र एवमस्ति, एकं दिनमपि अनपहाय पठति इत्यर्थः। तृतीयमस्ति द्रव्यं। तत्र कालवाचकशब्दः अस्ति, द्रव्यमपि अस्ति। पश्यतु, गुडश्च धानाश्च गुडधानाः इति। धानाः नाम भृष्टयवाः, किमपि भवतु, धानाः इति तत्तु किमपि धान्यविशेषः। भृष्टयवाः इति अत्र उक्तं, यवः इति धान्यविशेषः। तद् भर्जितधान्यं। यदा यदा वयम् इदानीम् आधुनिककाले इदानीं चिक्की इत्यादिकं वयं वदामः, यदा यदा तत्र तदेव गुडधानम् इत्युक्ते। गुडधानम् इत्युक्ते तदेव। यदा गुडे धान्यं स्थापयित्वा यत् निर्माणं करोति गुडधान इति। गुडधानाः नाम द्रव्यं। तत्र द्रव्यभूतैः गुडधानैः तत्र किं भवति, निरन्तरसंयोगः मासस्य। इत्युक्ते प्रतिदिनं खादितुं तत्र एतद् भवति इत्यर्थः। एकदिनमपि नास्ति इति न, प्रतिदिनं गुडधानाः, प्रतिदिनं तस्य खादनं भवति। तर्हि यदा गुडधानाः इति पुरातनकालस्य उदाहरणम्। इदानीं तु किमपि भवन्तः मासं लड्डुकं, मासं जिलेबी, मासम् एतत् इत्युक्ते मासस्य प्रतिदिनम् एतद् भवति। एकदिनमपि लड्डुकखादनं नास्ति इति न, इति प्रतिदिनं करोति इत्यर्थः। एकं दिनमपि अनपहाय गुडधानाः सन्ति इति तस्य अर्थः। तस्मात् मासात् द्वितीया विभक्ति भवति एतेन सूत्रेण। एतत् सर्वं
कालवाचकस्य कालवाचकशब्दः अनन्तरं तस्य केन केन सह गुणेन सह सम्बन्धे निरन्तरे अत्यन्तसंयोगः कालवाचकस्य क्रियासम्बन्धः निरन्तरसंयोगः कालवाचकस्य द्रव्यसम्बन्धः इति उक्त्वा अनन्तरं पुनः तत्र किमस्ति तत्र अध्व अत्यन्तसंयोगे उदाहरणानि अध्व अत्यन्तसंयोगः अध्व अत्यन्तसंयोगः इत्युक्ते मार्गवाचकशब्दः तत्रापि गुण क्रिया द्रव्यम् इति भवति पुनरपि यदा पश्यतु योजनं कुटिला नदी इति उदाहरणं योजनं कुटिला नदी कथमस्ति तत्र कौटिल्यं नाम गुणः कुटिलता इति वक्रता यदा योजनं योजना इति एक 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 परिमाणवाचकः शब्दः दूरस्य 1 किलोमीटर् 1 मैल् इव तादृशमस्ति तर्हि योजनं कथमस्ति कुत्रापि सरलतया नदी नास्ति सर्वत्र केवलं वक्रमार्गेण एवं गच्छति इति सर्प इव तर्हि योजनं कुटिला नदी इति तस्य कौटिल्यं नाम गुणः तेन निरन्तरं संयोजकः योजनस्य तत्र सूत्रे तत्र किमस्ति अध्वशब्देन अध्वपरिमाणं विवक्षितम् अन्यथा अध्व इति शब्दः नास्ति अध्व इति शब्दस्य प्रयोगः नास्ति अध्व इति शब्देन अध्वपरिमाणं तत्र विवक्षितमस्ति तस्मात् तत्र किं भवति योजनम् इत्यस्मात् द्वितीया प्रकृतसूत्रेण दीर्घा च नदी योजनम् अविव्याप्य अविच्छिन्नतया वक्रा इत्यर्थः तस्य सारार्थः कः योजनं तावत् इतस्मात् आरभ्य तावत् पर्यन्तम् 1 किलोमीटर् पर्यन्तं किं भवति अभिव्याप्य पूर्णतः अविच्छिन्नतया वक्रा कुत्रापि स्ट्रैट् नास्ति सर्वत्र वक्ररूपेण गच्छति इति तस्य कथनस्य आशयः योजनं पठति इति अस्ति तत्र कः आशयः पठनमिति क्रिया एकः बालकः गृहतः निर्गतवान् सः बस् याने वा कार्यानेन वा केनापि प्रकारेण गच्छति तर्हि सः बस् याने वा कार्याने वा उपविश्य पुस्तकं स्वीकृत्य निरन्तरं पठति तर्हि एकयोजनदूरम् इतः पठनम् आरब्धवान् एकं योजनदूरं सः तदेव कृतवान् मध्ये ब्रेक् न कृतवान् इति तस्य कथनस्य आशयः योजनं पठति इति योजनं पठति इति चलित्वापि पठित्वा गन्तुं शक्यते परन्तु दृष्ट्वा गन्तव्यं पठति अन्यथा कदाचित् पतति तर्हि पठनं यदा तस्मादेव अहं कुत्रापि याने वा कुत्रचित् उपविश्य इति गच्छति इति तत्र पठनक्रियया निरन्तरसंयोगः योजनम् अतः योजनात् द्वितीया प्रकृतसूत्रेण कश्चित् तत्र किं कः अर्थः तस्य कश्चित् गच्छन् अत्र तु गच्छन् इति अस्ति पुरातनकालस्य उदाहरणं तस्मिन् काले मार्गे यानानि अपि न भवन्ति सः एकः एव भवति गमनकाले इदानीं तु गच्छन् पठितुं न शक्नोति गच्छन् यदि पठति पुनः द्वितीयदिवसे पठनस्य आवश्यकता एव न भवति तेन तस्मिन्नेव दिने सर्वं सम्यक् भविष्यति तर्हि पुरातनकालस्य उदाहरणमिति गच्छन् सः किं करोति एकग्रन्थं स्वीकृत्य पठन् एवं गच्छति तर्हि सः एकयोजनं तत्र गतवान् तदा तत्र तावत्पर्यन्तं सः पठन्नेव आसीत् निरन्तरं पठति इत्यर्थः योजनं पर्वतः अर्थात् एकयोजनदूरपर्यन्तं पर्वतः द्रव्यभूतेन पर्वतेन निरन्तरसंयोगः योजनस्य अतः योजनात् द्वितीया प्रकृतसूत्रेण तत्र भवति योजनम् अभिव्याप्य अविच्छिन्नतया पर्वतः राजते इत्यर्थः तत्र तावद् दूरपर्यन्तं यदा एकयोजनपर्यन्तं पूर्णं यदा प्रवाससमये वयं द्रष्टुं शक्नुमः कदाचित् मार्गस्य पार्श्वद्वयेपि पर्वताः भवन्ति बहु दूरपर्यन्तं तद् दृश्यते अर्थात् तत्र मध्ये विच्छेदः न भवति तथा तादृश अर्थः तस्य अस्ति योजनं पर्वतः इति योजनपर्यन्तं सर्वत्र तत्र पर्वतानां शृङ्खला अस्ति कुत्रापि विच्छेदः नास्ति इति अत्यन्तसंयोगस्य तत्र आशयः यदि अविच्छिन्नतया पर्वतः राजते इति तस्य आशयः एवं तत्र भवतां पुस्तकेपि तत्र कानिचन उदाहरणं पश्यन्तु इह द्वितीया स्यात्
मासं कल्याणी। मासं कल्याणी इत्युक्ते कः अर्थः? मासं कल्याणी इत्युक्ते किमस्ति? मासं कल्याणी भवति इति। 30 दिनात्मकः मासः, तस्मिन् अविच्छिन्न मङ्गलवान् इत्यर्थः। पूर्णरूपेण मङ्गलमस्ति इति। यदा वयं श्रावणमासः इति वयं वदामः, श्रावणमासः भवति। श्रावणमासः इति मासं कल्याणी अस्ति, उत्तममासः इति भवन्ति। तत्र पूजादिकं जनाः कुर्वन्ति, तर्हि तत् पूर्णं कल्याणं भवति तस्मिन् समये इति। अत्र क्रिया अत्यन्तसंयोग तत्र तत्र एतदस्ति गुणस्य। द्वितीयमस्ति क्रिया अत्यन्तसंयोगे मासमधीते, तद् वयं दृष्टवन्तः। 30 दिनात्मके प्रतिदिनम् उचितकाले निरन्तरम् अधीत इत्यर्थः। तत्र द्रव्य अत्यन्तसंयोगे उदाहरति मासं गुडधानाः, मासे प्रतिदिनं निरन्तरं गुडधानाः सन्ति इत्यर्थः। काल अत्यन्तसंयोगम् उदाहृत्य अध्व अत्यन्तसंयोगे उदाहरति क्रोशं कुटिला नदी। मासस्य द्विरिति। तत्र तत्र किमर्थम् अत्यन्तसंयोगे इति उक्तं चेत् एकनिमेषेण अहं समापयामि। मासस्य अत्यन्तसंयोगे इति किमर्थम्? अत्यन्तसंयोगे इति पदस्य कः लाभः, तत्र किं प्रयोजनम् इति अस्ति तत्र प्रश्नः। तर्हि तस्य प्रश्नस्य उत्तरमुक्तं। तत्र तस्य उदाहरणम् एवमस्ति, यदा तत्र अत्यन्तसंयोगः अस्ति चेदेव द्वितीया विभक्तिः भवति, अन्यथा न भवति। अन्यथा किं भवति? षष्ठी विभक्ति भवति, षष्ठी विभक्तिप्रयोगः भवति। पश्यतु तत्र मासस्य द्विः अधीते इति अस्ति। 30 मासः, 30 दिनात्मकः मासः, तत्र द्वयोः दिनयोः प्रतिदिनम् एकवारम् इत्यर्थः। पठनमिति गुलिका स्वीकारः इव, यदा डॉक्टर मेडिसिन ददाति इव। प्रातःकाले एकगुलिका, सायङ्काले एकगुलिका, तदपि मासे द्विवारम् इव पठनं कुर्वन्ति केचन। तेषां विषये मासस्य द्विरधीते इति उच्यते। अर्थात् मासस्य 30 दिनात्मकः मासः, तत्र दिनद्वयम् एकनिश्चितसमये पठति इत्यर्थः। तत्र तु किं न भवति? तत्र द्वितीया न भवति, तत्र आदिनं पठति, तत्रैव द्वितीया विभक्तिः भवति। मासस्य क्रोशस्य एकदेशे पर्वतः इति द्वितीयम् उदाहरणं। क्रोशस्य एकदेशे पर्वतः इत्युक्ते क्रोशदूरमस्ति, तत्र केवलं किञ्चित् कस्मिंश्चित् भागे तत्र पर्वतः अस्ति, अन्यत्र नास्ति इत्यर्थः। तत्र षष्ठी विभक्ति भवति। यत्र अत्यन्तसंयोगः अस्ति तत्रैव द्वितीया विभक्ति भवति, अन्यत्र न भवति, तत्र षष्ठी विभक्ति भवति इति तस्य आशयः। इति एतावत् द्वितीया विभक्ति अत्र समाप्ता। अग्रिमे वर्गे वयं तृतीया विभक्तेः अध्ययनं। शान्तिमन्त्रेण अलङ्कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः। धन्यवाद।